ओम श्री परमात्मने नमः। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। अद्य श्लोकः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः पुरुषा कपिरमेयात्मा सर्वयोगविनिश्रितः। तत्र वृषाकपिः इति नाम्नः उपरि चर्चा भवेत्। वृषाकपिः इस नाम के ऊपर चर्चा करना है। कुत्रापि श्रुतम् अस्ति वा एतत् नाम? न। मयापि अधिकं न श्रुतं, किञ्चिदेव स्मरणे पठनकाले किञ्चित् श्रुतमेव। तर्हि भाष्यं पश्यामः। वृषा वृषा इति शब्दस्य अर्थमपि न जानामि। कपिः इत्युक्ते कपिः इति अस्ति, तर्हि कपिः इति किम् अस्ति इति पश्यामः। वृषा कपिः अत्र तत्र अच्युतम् इति नाम्नः उपरि न च्युतम् अच्युतम् इति शाश्वतं शिवमच्युतम् इति किमपि नारायण उपनिषदि अस्ति। अच्युतः शाश्वतं शिवमच्युतम् इति। पुनः तथा च भगवद्वचनं यस्मान्नच्युतपूर्वोऽहम् अच्युतस्तेन कर्मणा। यस्मात् अहम न च्युतः पूर्वः, मैं च्युत नहीं हूँ पहले से, इसलिए अच्युत हूँ। इति नाम्नां शतमाद्यं विवृतम्। इति नाम्नां शतमाद्यं विवृतम्। अस्तु। तत्र वर्षणात् सर्वकामानां धर्मो वृषः। वृषः कात् तोयात् भूमि भूमिपप भूमि भूमिमपादीति भूमिमपादिति कपिर्विराहः कपिर्वराहः। वृषरूप वृषरूपत्वात् कपिरूपत्वाच्च वृषाकपिः इति। वर्षणात् सर्वकामानां धर्मो वृषः। वृषः सर्वकामानां वर्षणात्, सारे कामनाओं को वर्षित करने के कारण सर्वकामनाः वर्षणं करोति इति वृषः इति। वृषः यद्यद् वयम् इच्छामः तत्सर्वं वर्षति, तत्सर्वं ददाति इति। वृषः पुनः कात् तोयात्। कात् इत्युक्ते तोयात्। ओहो कात् तोयात् भूमिम् अपा अपादिति इति कपिः। कपि शब्दस्य अर्थः तत्र द्विधा प्रयुक्तम् अस्ति। कात् इत्युक्ते भूमिना इति। क इति शब्दस्य अर्थः भूमिः इति। अल्पप्राणककारः भूमि तत्त्वं दर्शयति। कात् भूमिना भूमिः नास्ति, जलं। क इति अल्पप्राणककारः जलं, जलात् भूमिं भूमिम भूमिमपादिति। भूमिमपात् इत्युक्ते भूमिं रक्षितवान्, भूमिम् अपात् इति कपिः इति। वराहः इति कपिः इति शब्दस्य अर्थः वराहः इत्येवं वराहावतारस्य विषये उच्यमानमस्ति इति अत्र अस्ति। वृषरूपत्वात् कपिरूपत्वाच्च वृषाकपिः इति। वृषरूप होने के कारण इत्युक्ते कामनायाः वर्षणं करोति इति
वृषः पुनः कपिरूपत्वात् कपि इत्युक्ते जलेन भूमिं पाति इति कपिः कात् पाति कात् भूमिं पाति इति कपिः इति अर्थः एवं दत्तमस्ति वृषा कपिः इति कपिर्वराहः श्रेष्ठश्च धर्मश्च वृष उच्यते तस्मात् वृषा कपिं प्राह काश्यपो मां प्रजापतिः इति महाभारते शान्तिपर्वणि एकः श्लोकः अस्ति किमिति कपिर्वराहः श्रेष्ठश्च वराहः कपिः कपिः इत्युक्ते जलेन भूमिम् उद्धृतवान् इति कपिः वराहः श्रेष्ठश्च धर्मश्च वृष उच्यते धर्मश्च वृष इति सः उच्यते तस्मात् वृषकपीम प्राह इसलिए उसको वृषकपि कहा जाता है कश्यपो माम प्रजापति ही वो कश्यप ऋषि मुझे वृषाकपि कहता है एवं अस्ति इति महाभारते शांति पर्वणि इयानिति मातुं परिच्छेत्तुं न शक्यत अस्तु इयानिति मातुं परिच्छेत्तुं न शक्यत इयानि ये इतना है ऐसे मान करना और मान करना अशक्य है वृषा कपि ओ अमेयात्मा इति तद्विषये तत्र उच्यते अस्तु एतावत् पर्यन्तं वृषा कपि इति विषये किञ्चित् दृष्टमस्ति तर्हि एकवारं कोशे एकवारं पश्यामि कोशं मे वृषा इति वृषः इति शब्दस्य अर्थम् वृषा कपिः इति तत्र कोशे पश्यन् अस्मि अहम् वृषः इति शब्दः वृषसेचने वृष इत्युक्ते सेचनं यथा जलसेचनं जलसेचनम् इत्युक्ते स्प्रिङ्क्लिङ्ग् इति एवम् अर्थः वृषा प्रजनयिष्ये इति कविकल्पद्रुमः वर्षित्वा वृष्ट्वा वर्षित्वात् वृष्टि के कारण वृष इति विषये पुनः अन्यत् किमति वर्षयते इति वृषः वर्षयते बारिश करवाता है अस्य पंचमस्त्वरानुबंधे लेखक लेखकश्रमकृतः सुधी सुधीर्भिहति वृषः पुरुषव पुरुषगवः पुनः किमस्ति एतद्विषये ब्रह्मक्षत्रिय विट्शूद्र जाति भेदश्चतुर्विधाः शुक्लांगाः शुचयो अक्रुद्धा मृदवः शुद्धचेतसः अल्पाशिनो बहुबलाः वृषभाः ब्रह्मजातयः ओहो वृषभाः अपि इत्युक्ते वृषभ शब्दः अपि तत्र उच्यते वृषभाः अपि वृषभेषु अपि चतुर्वर्णः भवति इति वदन्ति तत्र ब्रह्मजाति वृषभः कथं भवति तत्र शुक्लांगाः अंगानि शुक्लानि भवन्ति शुचयः शुद्धाः भवन्ति अक्रुद्धाः मृदवः शुद्धचेतसः अल्पाशिनः अल्पमेव खादन्ति बहुबलाः बहुबलं भवति वृषभा ब्रह्मजातयः द्वयोर्लक्षणसम्बन्धात् द्विजातिर्वृषभो भवेत् त्रिलक्षण तत्र वृषभस्य विषये किमपि बहु तत्र वृषली शारदं वृषणं यद्वै अस्तु वृष इति राशिः अस्ति मेषवृषभः इति तर्हि वृष इति शब्दस्य अर्थः धर्मः इत्यपि
अर्थः अस्ति, यथा धर्मः इति। अ, तर्हि तत्र शिवस्य पुरतः सर्वदा वृषभः भवति खलु, तर्हि धर्मः एव वृषभस्य तत्र रूपेण अस्ति इति। धर्म ही वृषभ के रूप में है। धर्मः एव शिवं प्रति नयति इति। धर्म ही शिव के पास ले जाता है एवं एवं तत्र तात्पर्यं स्वीकर्तव्यम् अस्ति। पुनः किं किम् अस्ति, भाख्यै भाख्य औषधि, वृषभाख्य औषधि, कोई औषधि है वृषभ। पुनः मूषकः इत्यपि अस्ति, श्रेष्ठः इत्यपि अस्ति, वृषः सुकृतः, शुक्रलः, शुक्रलः इत्यपि अस्ति। सेचने प्रजा प्रजनन प्रजनन सामर्थ्ये सामर्थ्ये ऐश्वर्ये, प्रजनन सामर्थ्य में और ऐश्वर्य में। हाँ, हाँ, तत्र पुनः किम् अस्ति, वृषभे पुंगवे मेषादितो द्वितीये राशौ, मेषादि दृषि द्वितीय राशि में कोई एक पुरुष भेद में एकादश मनुकालीने, एकादश मनुका, इंद्रे धर्मे, इंद्र में धर्म में, श्रृंगिमणि श्रृंगिमित्रे, मूषके शुक्रयुक्ते, वसुस्थान भेदे, वासव वासक वृक्ष वृक्षे, रात्रौ जटां कामे। अस्तु, बहुविध अर्थाः सन्ति। वृष, तत्र कपिः, कपिः इति शब्दस्य अर्थः कः इति एकवारं पश्यामि। कपि, वृषाक शब्द अस्ति श्रूयते कि खलु? कपि अस्ति, भिन्न अस्ति? वृषाक अस्ति कि वृषाक कपि अस्ति? कथं? वृषा कपिः, वृषा कपिः इति एकः शब्दः अस्ति। हाँ। कंपते यः सदा, जो सर्वदा कंपन करता है वही कपि, कपि चलने इति। तत्र कपि शब्दस्य एवम् एकः अर्थः अस्ति, सर्वदा कंपनं करोति इति। कुण्डिकम्प कम्प्योर्नलोपश्च इति प्रत्ययः। वानरः इत्यमरः, सिह्लकः, मधुसूदनः इति मेदिनी, सिह्लकः, सनात् सनात् सनातनतमः, कपिलः कपिलव्ययः इति धर्मधात्रिका इति शब्दमाला, करञ्जभेदः। अस्तु, कपि इत्युक्ते वानरः इति एकम् अस्ति। पुनः वानरे अमरः, शिलारस, शिलारस इति अस्ति सिह्लके, गन्धद्रव्ये। नारायणे, नारायणे अपि अस्ति, कपिलः कपिलव्ययः इति। कं जलं, कं जलं रश्मिभिः पिबतीति कपिर्वराहो वा। ओ, कम जलम, जल को रश्मिभिः, रश्मियों से पिबती कपिः, क क इत्युक्ते जलं पिबति, कम जलं रश्मिभिः पिबति इति कपिर्वराहो वा, कपिर्वराहः इति वचनात् महाभारते। कादुदकात् भूमिं पाति उद्धरति इति पा क, पा धातु अस्ति, पा, कपि इत्युक्ते भूमि को जल जल से भूमि को पालन करने वाला कपि। पुनः अर्थः अस्ति स्वरश्मि भी, खुद के रश्मियों से पानी को पीता है, जलम पिबती इति कपिः इति
नारायणे अपि कपि शब्दस्य प्रयोगः अस्ति। वराह है, वराह के लिए। पुनः धात्रिकायाम, आम्ला, धात्रिका इत्युक्ते आम्ला में। पुनः करञ्ज, तत्र धात्रिका रात्रौ न स्वीकर्तव्या इति श्रुतं मया। रात्रि काल में उसको खाना नहीं चाहिए, आंवले को। पुनः करञ्ज भेदे पुनः गर्भिण्यः तत्र न खादन्ति इत्यपि श्रुतं, न खादितव्यम् इति। किन्तु बहु उत्तम औषधम् अस्ति। भोजनपूर्वं, भोजनमध्ये, भोजनान्ते च स्वीकर्तुं शक्यते इति। सत्यम्। अस्तु, करञ्जभेदे कपिक्रीडवर्णत्वात् रक्तचन्दने, रक्तचन्दने अपि कपिः इति शब्दः अस्ति। पिङ्गले पुनः अस्तु एवम् अस्ति। द मंकी हनुमान, टाइटल ऑफ विष्णु और कृष्णा। एवं तत्र सूर्याय अपि कपि शब्दः अस्ति। एन एलिफेंट, एम्ब्लिका, विष्णु कृष्णा of several men of a school, female ape. अस्तु, एवम् अर्थः इत्यादयः सन्ति। कपि इत्युक्ते मुख्यतया वराहः इति प्रधानतया स्वीकृतम्। अधुना वृषा कपिः इति पश्यामि कोशे। वृषा, ओहो, वृषा कपिः, वृषा कपि इति लब्धम्। कोशे किमस्ति? वृषा कपिः पुल्लिङ्गे, वृषः कपिरस्य, कपिः अस्य इति। इत्येषा मपीति दीर्घः। इत्यस्य वृषौ उज्ज्वलदत्तः विष्णुः। विष्णुः इति अर्थः। यथा हरिवंशे ततो विभुः प्रवर प्रवरवराहरूप धृक्, ततो विभुः प्रवह वराहरूप धृक्, वृषा कपिः वृषा कपिः प्रसभ मथैक दंष्ट्रया इति। विष्णु हरिवंशे, हरिवंश पुराणे तत्र किमस्ति? ततो विभुः, उसके बाद विभुः प्रवर वराह रूप धृक, प्रवर वराह रूप धृक, वृषा कपिः प्रसभ मथैक दंष्ट्रया, एक दंष्ट्रा से, एक दांत से ऐसा। शिवः इत्यपि अर्थः अस्ति। यथा हरिवंशे वृषा कपिश्च शंभुश्च कपर्दी रैवतस्तथा इति शिवस्य कृतेपि वृषा कपिः इति। अग्निः अपि वृषा कपिः इति मेदिनी। इन्द्रः इति वृषाकपायी शब्दस्य शचीवाचकत्वदर्शनात्। यथा भागवते एवं सिञ्चोदितो विप्रैर्मरुत्वान् मरुत्वान् अहनद्रिपुं, मरुत्वानहनद्रिपुं ब्रह्महत्या हतो तस्मिन् नाससाद वृषाकपिं। सूर्यः इति अर्थे महाभारते प्रयुक्तमस्ति। पुनः त्वं हंसः सविता भानुरंशुमा अंशुमाली वृषाकपिः इति। त्वं हंसः सविता भानुरंशुमाली वृषाकपिः। तुम हंसो भानु अंशुमाली वृषाकपिः इति। एवं अस्ति।
तत्र नारायण कृष्ण इत्यादि वृषाकपि तत्र अस्ति नाम। तर्हि शिवः इत्यपि अस्ति वृषाकपिः इति शब्दस्य। पुनः अग्रिम किम् अस्ति? अग्रिमश्लोके पञ्चविंशतिश्लोके वृषकर्मा वृषाकृतिः एवम् अपि अस्ति। वृषाकृतिः, वृषकर्मा वृषाकृतिः। अमोघः अस्तु, तर्हि पुण्डरीकाक्षः ते वृषकर्मा पश्यामः। वृषा। हम्म। महादेवे विष्णु अग्नौ मेदिनि। अस्तु, एतावदस्ति। वृषाकपिः इत्युक्ते वर्षणात् वृषः इति। वर्षण करता है कामनाओं के। और वराह अवतार। तर्हि वराह अवतारस्य विषये किं चिन्तनीयं? तर्हि वृषाकपिः इति नाम अस्ति विष्णोः। सः जलात् भूमिं रक्षितवान् इत्यादि विषये किमस्ति? एकवारं पुराणम् अवलोकयामः चेत् स्पष्टतया ज्ञायते। अधुना पुराणम् अहं तु ग्रन्थान् न पठितवान् सर्वान्। तत्र एकं तु भावप्रधानं भवति, भावप्रधान होता है। पुराणकथाः भावप्रधानाः भवन्ति प्रथमं। द्वितीयं तद्विचार, पुनः तत्व तत्वज्ञानं प्रयच्छन्ति। कोई तत्वज्ञान को वो देते हैं, कथा रूपेण भवन्ति। किन्तु अस्माकं कृते एवं भासते, हे एतत् सर्वं सत्यमस्ति वा, एवं भवति वा? तत्तु प्रधानं नास्ति, भावं तु सत्यमेव अस्ति, भावः तु सत्यमेव। पुनः तत्र विद्यमानं तत्त्वं तु सत्यमेव। कथायाः स्वरूपं यत्किमपि भवतु, तत्तु क्रमः यदस्ति तत्तु वास्तवमेव अस्ति। क्रमः इत्युक्ते कथायाः एवं भवति चेत् अग्रे एवं परिणामः भवति। यथा कश्चन गुरुः शापं ददाति, तर्हि तस्य परिणामः तथैव भवति इत्यादि। इत्युक्ते कारणं परिणामः इति यत्किमपि उच्यते तदपि प्रायशः तत्र सर्वत्र सम्यक् एव भवति। किन्तु कथाभागे वयम् एवं पश्यामः चेत् तत्र मिराकल् अधिकमस्ति वा इति। तद्विषये सम्यक् रूपेण तत्त्वं चिन्तनीयमस्ति इति अहं चिन्तयामि। तत्र वृषाकपिः वराहावतारस्य विषये किञ्चित् पुराणोल्लेखं पठामः चेत् सम्यक् ज्ञायते। वृषाकपि इति शब्दस्य अर्थः। भगवत मध्ये अस्ति वराह अवतार विषये। हाँ? ओहो, भागवत में, हाँ, भागवते अस्ति। दश अवतार से कथा अस्ति खलु तत्र। हम्म। तर्हि एक अवतार अस्ति खलु वराह। अस्तु, अधुना किञ्चित् पश्यामि किमपि लभ्यते वा। किञ्चित् अध्ययनं नास्ति खलु अस्माकम्, अतः केवलं कश्चन एतस्य विषये प्रश्नाः भवितुम् अर्हति। कश्चन वदति, भगवान् कथं वराहरूपं किमर्थं धरति, वराहरूपं किं धारणं किया, अथवा वराहावतारस्य कः विशेषः, अथवा पृथिवीं सः दन्तैः, दन्तस्य अन्तः पृथिवीं सः संस्थाप्य आगतवान्। उसके दांतों के अंदर पृथ्वी को धारण करके पानी से बचाकर और किसी राक्षस से बचाकर आया, एवं अपि उच्यते। अत्र तात्विकविषयः कः इति एकवारं द्रष्टव्यः। तात्विकविषयको ही देखना है। वरान् आहन्ति इति दुर्गः पशुविशेषः। वरा इति भाषा तात्पर्यः। शूकरः इति एवमस्ति पर्यायपदम्। अस्य मांसस्य गुणाः वृष्यत्वं वातघ्नत्वं, वात को कम करता है इसका मांस।
बलवर्धनत्वञ्च इति आयुर्वेदशास्त्रं किञ्चित् वर्णयति प्रायशः, अथवा इति राजवल्लभः वदति अस्य वृषभस्य वराहस्य मांसगुणम् इति। बद्धमूत्रत्वं विरू विरूक्षणत्वञ्च इति तत्रैव पाठान्तरम् अन्यत् शूकरशब्दे द्रष्टव्यम्। वराहै विपुलः। अहम् अध्ययनं कुर्वन् अस्मि। भवन्तः मध्ये किमपि वक्तुम् इच्छन्ति चेत् वदन्तु, कुछ बोलना चाहेंगे तो। शिशुमारः वराहीकन्दः इति राजनिर्घण्टः गन्धर्वो। अस्तु, वराहावतारस्य विषये अधिकम् अत्र न दृश्यते, पठितुं विषयः तावत् न दृश्यते अत्र। भवतु, एतद्विषये वयं क्रमान्तरे अथवा दिनान्तरे अवलोकयामः अन्यस्मिन् दिने। यदि सम्यक् रूपेण चिन्तनं तु इतोपि सम्यक् भवेत्। केवलं शब्दस्य स्थूलार्थं ज्ञातं। वृषा कपिः इत्युक्ते कामनाः वर्षयति, कामनां देता है इति शब्दस्य अर्थः जलं स्वशक्त्या पिबति, रश्मिभिः पिबति, पानी को खुद के रश्मियों से पान करता है। कपिः, पानी को पीने वाला, कपिः इति एकः अर्थः, अथवा पानी से पृथ्वी को रक्षणा करने वाला कपिः इति वराहावतार विशेषस्य एतदस्ति। नृसिंहावतारस्य विषये किञ्चित् पठितमस्ति। किमपि वराहावतारस्य विषये स्तोत्राणि सन्ति वा? न न जानामि, लभ्यते। किन्तु तत्र शिवपुराणे किञ्चित् एवं किञ्चित् ओ, अस्ति। वराहस्तोत्रम् इति अस्ति। ऋषयः ऊचुः जितं ते अजितं यज्ञभावनात्, जितं ते अजितं यज्ञभावनात् त्रयीं तनुं स्वां परिधुन्वते नमः। यद्रोमगर्तेषु निलिल्युद्धर्वसास्तस्मै कारणसूतकाते नमः। रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकम्। रूपम तवैतन्ननु दुष्कृतात्मनाम, जो लोग दुष्कृत है, दुष्ट कर्म करते हैं, उन लोगों के लिए दुर्दर्शनम देव यदध्वरात्मकम। दुर्दर्शनम, तुम्हारा देह देखना ही दुर्दर्शन है दुष्ट लोगों के लिए। छंदांसि यस्य त्वचि बर्हिरोमः। छंदांसि यस्य त्वचि, जो छंदांसी मतलब वेद के छंदस जो भी है, हाँ, वो सब त्वची बर्हि रोमसु, बर्हि त्वचा में, रोम में इत्यादियों में, वही छंदांसी वेद ही है तुम्हारे। आज्यम दृषि त्वंघ्रिषु चातुर्हो चातुर्होत्रम सृक्तुंड आसीत् सुव ईशनासयोरिडोदरे चमसा कर्णरन्ध्रे। इत्युक्ते तत्र तस्य अंगांगे के सन्ति इति इत्यादि उच्यते। ग्रहास्तु ते यच्चर्वणन्ते भगवन् अग्निहोत्रम्। यच्चर्वणम, हे भगवान अग्निहोत्रम, वो ग्रहों को चर्वण करना ही अग्निहोत्र। किमपि अत्र एकवारम् अन्यत् एकं स्तोत्रं पश्यामि। वराह कवचम् इति एकम् अस्ति। आद्यं रङ्गमिति प्रोक्तं विमानं रङ्गसंज्ञितं श्रीमुष्णं वेङ्कटाद्रिं च सालग्रामं च नैशमीम्।
तोयाद्रिं पुष्करं चैव नरनारायणाश्रमम् अष्टौ मे मूर्तयः सन्ति स्वीयं वक्ता महीतले रुद्रमुखनिर्णीतमुरारिगुण सत्कथा सन्तुष्टा पार्वती प्राह शङ्करं लोकशङ्करं श्रीपार्वती उवाच श्रीमुष्णेशस्य महात्म्यं वराहस्य महात्मना श्रुत्वा तृप्तिर्न मे जाता मनः कौतूहलायते। मेरा मन कौतूहल है वराह की कथा सुनकर, मेरा तृप्ति नहीं हो रहा है। श्रोतुं तद्देव माहात्म्यं तस्मात् वर्णय में पुनः, उसको सुनने के लिए मन हो रहा है, फिर से मुझे उसके बारे में वर्णन करो। श्री शंकर उवाच, शंकर ने कहा शृणु देवी प्रवक्ष्यामि श्रीमुष्णेशस्य वैभवम्। श्री उष्णेश का वैभव को मैं कहता हूँ। यस्य श्रवण मात्रेण महापापैर्विमुच्यते, महापापों से मुक्त हो जाता है इसके श्रवण से ही। सर्वेषामेव तीर्थानां तीर्थराजोभिधीयते, सारे तीर्थों का तीर्थराज कहा जाता है। नित्य पुष्करिणी नाम्नी श्रीमुष्णेया च वर्तते, जाता श्रामापः क्षमापः पुण्या वराह श्रमवारिणा। विष्णोरंगुष्ठ संस्पर्शात् पुण्यदा खलु जाह्नवी, विष्णोः सर्वांग संभूता नित्य पुष्करिणी शुभा। महानदी सहस्रेण नित्यदा संगता शुभा, सुकृत् स्नात्वा विमुक्ताघा सद्यो याति हरेः पदं तस्याग्नेयव। दृष्ट्वा श्वेतवराहं च मासमेकं नयेद्यदि, कालमृत्युं विनिर्जित्य आधिव्याध्या विनु। अत्र वराह वर्णनं किमपि कुत्रापि अस्ति वा? वराह पञ्चकम् इति किमपि अस्ति? प्रह्लादाह्लादहेतुं प्रह्लादाह्लादहेतुं सकलगुणगणं सच्चिदानन्दमात्रं संह्यासत्योर्ग्रमूर्तिं सदभयमरिशङ्खौ रमां बिभ्रतं च वामाङ्कस्थधराक। अस्तु, अत्र सम्यक् रूपेण ओहो, तत्र वराहस्य नाम एवमस्ति महीनाथः पूर्णानन्दा पूर्णानन्दः जगत्पतिः निर्गुणः निष्कलः अनन्तः दंडकांतकृतः, दंड के अंत करने वाला, अव्ययः हिरण्याक्षांतकृतः, हिरण्याक्ष को अंत करने वाला, देवः पूर्ण षाड्गुण्य विग्रहः सर्वप्राणिहिता। एवं बहूनि नामावल्यः सन्ति तस्य, अष्टोत्तरशतनामाः। अस्तु, एतद् विषये अधिकम् अध्ययनम् अपेक्षते। ज्यादा अध्ययन करेंगे तो अच्छे से बोल पाएंगे। अस्तु, अद्य समापयामि। अद्य तथा सम्यक् न जातम्, इतोपि बहु चर्चितव्यमस्ति, अद्य समापयामि। अस्तु, श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् सर्वं यत् सकलं परस्मै नारायणायेति समर्पयामि।